अस्तु। आरम्भं करोतु। क्षम्यतां महोदय, अन्म्यूट् मध्ये एव उक्तवती। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिंदू धर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षण अनुकुर्याम विश्वं शांति समन्वितम्। अद्य इदानीं वयं गतसप्ताहे सन्धि विषयक वर्गस्य आरम्भं कृतवन्तः, परन्तु बहु अल्पकालः एव आसीत् अस्माकम् आरम्भे। तेन कारणेन एकवारं तस्य पुनस्मरणेन सह वयम् अग्रे गच्छामः। गतवर्गस्य तत्र एवमस्ति, अहं स्क्रीन् शेर् करिष्यामि। अक्षरप्रकरणम् इति वयम् आरब्धवन्तः। अहं केवलं यदा वयम् अन्तिमवर्गे या चर्चा जाता तावत्पर्यन्तं केवलम् एकवारं रिवैण्ड् करोमि, तदनन्तरम् अद्यतन विषयं प्रति वयं गच्छामः। तत्र एवमस्ति, अक्षरप्रकरणम् इति वयम् उक्तवन्तः। अक्षरं नाम नक्षरं नक्षरति इति अक्षरम् इति वयं यः तस्मिन् वर्गे वयं दृष्टवन्तः। तदनन्तरं तत्र यदा अक्षरस्य किञ्चित् विवरणमपि मया कृतं। तत्र श्रवणेन्द्रियग्राह्यम् अक्षरं तच्च कण्ठताल्वाद्यभिघातेन अभिव्यज्यते इति उक्तं। तदनन्तरम् अक्षरस्यैव नामान्तरमस्ति वर्णः इति, तदपि वयं गतवर्गे वयं दृष्टवन्तः। संस्कृताक्षराणि 49 इति उक्तं। सामान्यतः प्रयोगे सन्ति। अहं पाणिनीयशिक्षानुसारं वर्णाः 63 वा 64 इति तस्मिन् विषये उक्तवान् आसम्, परन्तु प्रयोगदृष्ट्या एते सामान्यतः तत्र स्वराः 22 स्वराः भवन्ति। तदनन्तरं पुनः अयोगवाहाः इति 4 भवन्ति इति अहम् उक्तवान्। तदनन्तरं व्यञ्जनानि 33, वर्गीयव्यञ्जनानि 25, अवर्गीयव्यञ्जनानि 8। तदा एवं तस्य विभागः इदानीम् अस्माभिः गतवर्गे वयम् आरब्धवन्तः। तत्र एकः विभागः अस्ति, तत्र स्वराः इति एकः विभागः। तत्र अहम् उक्तवान्, स्वराणां लक्षणं नाम स्वराणां स्वभावः नाम स्वयं राजन्ते इति स्वराः। स्वयं राजन्ते इति स्वराः, स्वरस्य डेफिनिशन् तदा अस्ति। स्वयं राजन्ते इति तत्र स्वराः भवन्ति। तत्र स्वरविवरणे एकं तु अक्षराणां विभागे स्वराः भवन्ति, तदनन्तरं पुनः अयोगवाहाः, तदनन्तरं व्यञ्जनानि चैति अक्षराणि त्रिविधानि भवन्ति इति वयं दृष्टवन्तः। स्वराः, अयोगवाहाः, व्यञ्जनानि। स्वराः 22। स्वराः नाम स्वतन्त्रतया स्पष्टम् उच्चार्यमाणाः वर्णाः इति तस्य डेफिनिशन्। अर्थात् स्वराः नाम स्वतन्त्रतया भवति, स्वतन्त्रतया स्पष्टम् उच्चार्यमाणाः वर्णाः स्वराः। तदनन्तरं पुनः स्वराश्च त्रिविधाः स्वराः भवन्ति। तत्र किमस्ति, ह्रस्वस्वराः, दीर्घस्वराः,
प्लुतस्वराश्चेति तत्र एकमात्राकालेन यस्य वर्णस्य उच्चारणं भवति ते वस्तुतः ह्रस्वस्वराः तत्र दृश्यन्ते। तदर्थं पाणिनेः ऊकालोच्छ्रस्वदीर्घप्लुतः इति कश्चन नियमः, एकं सूत्रमस्ति तत्र, ऊकालः अच् ह्रस्वदीर्घप्लुतः इति। तत्र एवमस्ति, ह्रस्वदीर्घप्लुतः इति स्वराणां संज्ञात्रयम्, ह्रस्वस्वराः, दीर्घस्वराः, तदनन्तरं तत्र प्लुतस्वराः च इति त्रिधा विभज्यन्ते। तत्र कालानुसारं स्वराणां भेदः, कालः नाम उच्चारणकालः, उच्चारणकालानुसारं स्वराणां भेदः भवति। यदि एकः वर्णः स्वरः एकमात्रकालेन उच्चार्यते तर्हि तस्य ह्रस्व इति नाम। यदि मात्रा द्विमात्रा कालः भवति तर्हि दीर्घः इति तत्र व्यवहारः। यदा द्वितः अधिकं भवति तर्हि प्लुतः, यदा संबोधनादिषु प्लुत उच्चारणं भवति। हे कृष्णा इति कोऽपि आह्वयति, हे कृष्णा इति आह्वयति तर्हि तत्र मात्रात्रयं भवति, अथवा ततोपि अधिकं भवति चेत् तत्र प्लुत इति। तत्र ह्रस्वस्वरस्य उदाहरणं तत्र अस्ति, एते सर्वे ह्रस्ववर्णाः। कारण सन्धिं प्रति वयं गच्छामः, सन्धेः पूर्वं पूर्वपीठिका अस्ति एषा। यदा सन्धि अवगमनाय, सन्धि इति वर्णानां संयोगः भवति, वर्णानां संहिता वर्णानां संयोगः भवति, तर्हि तत्र सन्धिकार्यं करणीयं चेत् सन्धिकार्यकरणनिमित्तं वर्णानाम् अभ्यासः अत्यन्तम् अपेक्षितः। तदर्थमेव पूर्वपीठिकारूपेण एतदुच्यते। अ इ उ र लृ इति तत्र ह्रस्वस्वराः, एतावन्तः ह्रस्वाः भवन्ति। अ इ ऋ लृ इति एतावन्तः ह्रस्वस्वराः भवन्ति तत्र। तदनन्तरं पुनः अग्रे वयं गच्छामः चेत् तत्र इतोपि केचन अन्ये वर्णाः सन्ति, तद्वयं पश्यामः इति। एकनिमेषः। ए ऐ ओ औ इत्येते संस्कृते दीर्घाः एव, न कदापि ह्रस्वाः। एतेषां प्रयोगः सर्वदा द्विमात्राकालेन उच्चार्यन्ते, द्विमात्राकालेन उच्यन्ते। ए ऐ ओ औ एते वर्णाः भवन्ति, एते सर्वदा कदापि एतस्य ह्रस्वोच्चारणं नास्ति। तदा पश्यामः वयं दीर्घस्वराः। एतत् सर्वम् अस्माकं सन्धिकार्यनिमित्तं पूर्वपीठिका इति भवन्तः स्मरन्तु। द्विमात्रेण कालेन उच्चार्यमाणाः स्वराः दीर्घस्वराः, द्विमात्रेण कालेन उच्चार्यमाणाः। तत्र यथा उदाहरणाय तत्र एते सर्वे वर्णाः, आ इ उ र ए ऐ ओ औ, एते वर्णाः तत्र दीर्घवर्णाः भवन्ति। दीर्घः ऋकारः नास्ति, दीर्घः ऋकारः नास्ति, दीर्घः ऋकारः न भवति। तत्र यदा तत्र एकं तु ह्रस्वऋकारः भवति, तदनन्तरं प्लुतलुकारः भवति, मध्ये न भवति। एकः प्रश्नः अस्ति। एकनिमेषः। ऋ अत्र ऋ खलु, आ इ उ ऋ दीर्घः अस्ति, दीर्घः, परन्तु अत्र ह्रस्व। आमामां तत्र सत्यं सत्यं सत्यं, तत्र मुद्रणस्य समस्या अस्ति, अन्यत् किमपि नास्ति। तत्र इतोपि अधः किं वदामः, तत्र एक ऋकारः इतोपि भवति, तत्र दीर्घः एव भवति। सत्यं सत्यं सत्यं, भवता उक्तं सम्यक् अस्ति, करेक्ट्। तत्र कृपया भवन्तः म्यूट् कुर्वन्तु, अन्ये कृपया म्यूट् कुर्वन्तु, कृपया। एकनिमेषः। भवतः कल्पना एवमस्ति, अहं न जानामि तद् भवति वा इति। तत्र मुद्रणेपि कदाचित् यदा देवनागरी मुद्रणेषु कुत्रचित् मम तावत् सामर्थ्यमपि नास्ति, यदा
अहं तु कदाचित् अन्येषां साहाय्यं स्वीकृत्य सर्वं करोमि, केवलम् उत्साहेन करोमि। पश्यतु तत्र तद् मुद्रणं कदाचित् तथा एकनिमेषम् अहं प्रयत्नं करोमि, एकनिमेषं तत् कुर्वन् अस्मि। पश्यतु न तद् न सम्भवति, तत्र काचित् समस्या दृश्यते मम। अहमपि प्रयत्नं कृतवान् परन्तु न भवति। अस्तु, नाम भवता उक्तं करेक्ट् अस्ति, भवता उक्तं सम्यक्, तद् योग्यं। वयम् अग्रे गच्छामः। तत्र रु इत्यस्य पुनः अधः एक इतोपि मात्रा भवति। अस्तु, दीर्घः ऋकारः नास्ति। तदनन्तरं पुनः प्लुतस्वराः भवन्ति। प्लुतस्वरेषु एते त्रिमात्रेण कालेन उच्चार्यमाणाः स्वराः तत्र किं भवन्ति? तत्र प्लुतस्वराः इत्युच्यन्ते। तत्र एवमस्ति, यथा तत्र किं भवति? अतः त्रि इति दृश्यते, यत्र अथः त्रीणि, तत्र तद् वस्तुतः मात्रां दर्शयति, अनन्तरं त्रिमात्रा, इ इति त्रिमात्रा इति तत्र एवं मात्रा। यदि अधिकमात्राः सन्ति चेदपि तत्र एवं नास्ति, तत्सर्वं वस्तुतः प्लुतस्वराः इति उच्यन्ते। इत्थम् आहत्य 22 स्वराः भवन्ति। तत्र एकनिमेषः, तत्र व्याकरणे तस्य कृते तत्र एवमस्ति। तत्र भवन्तः यदा अनन्तरं पठितुं शक्नुवन्ति, तत्र एवं किञ्चित् एवं एकनिमेषः एतत् कार्यं करोति चेत् अहं तत्र तस्य सूत्रमपि दर्शयितुं प्रयत्नं कुर्वन् अस्मि। एकनिमेषः, कदाचित् भवति, कदाचित् अत्र स्पीड् नास्ति मम। यदा भवति तदा अहं दर्शयामि। अस्तु, पश्यतु, तत्र पश्यतु, एतत् पाणिनेः सूत्रमस्ति। एतत् सूत्रानुसारम् एतस्य ह्रस्व दीर्घ प्लुत इति एतत् सर्व शब्दाः कुतः आगताः इति एकः विषयः अस्ति खलु। यदा एतस्य वर्णस्य ह्रस्वः इति नाम, एतस्य वर्णस्य दीर्घः इति नाम, एतस्य वर्णस्य प्लुत इति नाम, एतत् सर्वं पाणिनिना कृताः संज्ञाः सन्ति। अर्थात् आचार्येण मम अद्य किञ्चित् अत्र इंटरनेट मध्ये किञ्चित् स्पीड् न्यूनमस्ति, तेन कारणेन तद् उद्घाटितुं कष्टं भवति। पश्यतु, एषः नियमः। एतस्य अत्र सूत्रमस्ति, ऊकालो अच् ह्रस्व दीर्घ प्लुतः। ऊकालः इति तत्र कालं दर्शयितुम् एकवर्णं स्वीकृतं, तत्र वर्णः स्वीकृतः। तत्र ऊकालः अच् ह्रस्व दीर्घ प्लुतः इति तत्र सूत्रमस्ति। तत्र पश्यतु, अनेन इति तस्य उच्चारणं, भवन्तः तद् उच्चारणं श्रुतवन्तः इति मन्ये। तत्र एवमस्ति, उ ऊ उ इति एतेषाम् अनेन सूत्रेण स्वराणां ह्रस्व दीर्घ प्लुताः दीयन्ते। तद् वस्तुतः भवन्तः अनन्तरं कदापि द्रष्टुं शक्नुवन्ति। 1 to 27 इति सिद्धान्तकौमुदी मध्ये ऊकालोच् ह्रस्व दीर्घ प्लुतः इति तत् सूत्रम्। एतदाधारेण ह्रस्वसंज्ञा दीर्घसंज्ञा प्लुतसंज्ञा च विधीयते। एते सर्वे पारिभाषिकशब्दाः, पाणिनिना कृताः शब्दाः सन्ति एते। तर्हि एतत् केवलं भवतां ज्ञानाय अत्र उपस्थाप्य वयम् अग्रे गच्छामः। अहं पुनः एव मम विषयं प्रति आगच्छामि। तत्र स्वराणां पुनः अन्तर्भेदाः इति विषयः। स्वराणाम् अन्तर्भेदाः के भवन्ति इति विषयः। तत्र स्वराणाम् अन्तर्भेदः तत्र एवमस्ति, पूर्वोक्तानां 22 स्वराणाम् एकैकोऽपि तत्र पुनः स्वरभेदः तत्र भवति। उच्चारणे यदा उच्चारणानुसारं, यदा विशेषतया तद् लौकिकप्रयोगेषु तथा न दृश्यते। लौकिकप्रयोगेषु स्वरः इति स्वरति इति स्वरः यदा उच्चारणस्थानानुसारं तत्र कथं तस्य उच्चारणं भवति इति तस्य ट्यूनिङ्ग् भवति, तद् वेदेषु अधिकतया भवति। तर्हि तदनुसारं स्वराणां पुनः त्रिधा भेदः अस्ति। एकं तु
उदात्तः अनन्तरम् अनुदात्तः तदनन्तरं स्वरितः इति स्वरितश्चेति त्रिविधः भेदः एताः संज्ञाः अपि पाणिनिना कृताः अर्थात् एते सर्वे प्रथमं तत्र कृते उच्चैरुदात्तः इति तत्र सूत्रमस्ति नियमः उच्चैरुदात्तः तदनन्तरं पुनः नीचैरनुदात्तः तदनन्तरं पुनः समाहारः स्वरितः इति त्रिधा तत्र सूत्राणि सन्ति किं किम् अस्ति उच्चैः उदात्तः अनन्तरम् अनुदात्तः नीचैः अनुदात्तः तदनन्तरं स्वरितः इति मध्ये तत्र एवमस्ति यदा वयं जानीमः यदा अस्माकम् एक प्लेन् इति वयं पश्यामः अत्र समान तस्य यदा तालु भागः अस्ति मध्यभागः तस्य ऊर्ध्वभागेन यद् उच्चारणं करोति स्वरस्य तद् उदात्त इति ओ इति उच्चारणं करोति उपरि तदनन्तरं तालु इति मध्यस्थानमस्ति तस्य अधः ओ इति यदा भवन्तः तत्र संगीतादिकं पठन्ति तर्हि किञ्चित् इतोपि अवगन्तुं शक्नुवन्ति यदा एकः मध्यस्वरः भवति सा रे ग म प थ इति भवति तदनन्तरं तत्रापि उच्चस्थायी अपि भवति नीचस्थायी अपि भवति यदा वयं पश्यामः तत्र ज इति अधः गच्छति उपरि अपि गच्छति तर्हि तत्र एवं स्वराणाम् उच्चारणस्थानस्य भेदः भवति यदा सा रे ग म इति उपरि अपि गच्छति सा रे ग अधः अपि गच्छति तर्हि एवम् उच्चारणे एवं स्थानभेदः भवति स्थानस्य किञ्चित् यदा उच्चारण तद् वस्तुतः तत्र स्वरभेदः भवति यदा वेदेषु एतस्य लौकिकप्रयोगे तु कोऽपि स्वरादिकानां प्रयोगः न भवति उदात्तानुदात्त स्वरितानां न भवति परन्तु वेदेषु एतद् वेदस्य प्रयोगे वेदमन्त्राणां प्रयोगे एतद् अनिवार्यमस्ति किमर्थम् अनिवार्यम् इत्युक्ते अन्यथा अर्थभेदः भवति अर्थभेदः भवति विपरीतफलं भवति यदा कोऽपि यज्ञे उपविश्य यदि उच्चारणं करोति उदात्तानुदात्त स्वरितादीनां पूजापाठः भवतु यज्ञे वा भवतु यत्र कुत्रापि वा मन्त्राणाम् उच्चारणकाले एतद् अनुसारमेव करणीयम् अन्यथा तस्य फलप्राप्तिः न भवति कदाचित् अहं पश्यामि एतेषु कालेषु यज्ञयागादिकं कृत्वा फलप्राप्तिः न भवति इत्यस्य कारणं कुत्रचित् जनाः वदन्ति अहं पूजादिकं कारयामि सर्वं कारयामि परन्तु यः पुरोहितः आगत्य पूजां कारयति सः यद् मन्त्राणाम् उच्चारणं करोति तत् सम्यक् अस्ति वा इति कः जानाति कः प्रमाणं तत्र तेन कारणेनापि कदाचित् फलसिद्धिः न भवति कदाचित् विपरीतफलमपि भवेत् यदा तादृशाः बहवः कथाः अपि संस्कृते सन्ति अस्तु नाम इदानीं कथाकथनस्य समयः नास्ति इति अहम् अग्रे गच्छामि महोदय पुस्तके दोषः अस्ति वा उदात्त उपरि उच्चैः स्वरः अस्ति वा कुत्र पुस्तके कुत्र अस्ति पुस्तके महोदय उदात्त किं पुटे किं पुटे उदात्त 3 नंबर 3 पेज नंबर पेज 3 उदात्त न पेज 3 मध्ये किमपि न दृश्यते न पेज 3 मध्ये किमपि सन्धि सन्ति इति पुस्तकमेव परन्तु तस्य बहु मुद्रणं भिन्नं भवति तेन कारणेन भवति हेडिंग वदतु विषयस्य हेडिंग अर्थात् तत्र शिरोवाचकं वदतु अन्तर्भेदाः स्वराणाम् अन्तर्भेदाः पूर्वोक्तानां 22 स्वराणाम् एकैकोऽपि उदात्तः अनुदात्तः स्वरितश्चेति त्रिविधो भवति इति वाक्यं तस्य उपरि पञ्च इति दत्तमस्ति उदात्त इत्यस्य उपरि तस्य अधः महोदय उदात्त shouldn't there be a line on top of the e u because you're saying it should be high note right udatta is high तत्सर्वम् इदानीं रैट् सुरिता यदा तत्र उपरितनवर्णविषये भवति वा भवति एवमेव 111 इति आमां तद् तत्र चिह्नितमस्ति अहं वदामि तस्मिन् विषये वदामि
हा इदानीं पश्यतु वेदोच्चारणे उदात्तादीनाम् अभिज्ञानं सुकरम् एतान् उदात्तादीन् वेदपुस्तकेषु इत्थं प्रदर्शयति तत्र एवमस्ति पश्यतु यदा यथा वेदेषु कथं भवति वेदानां मुद्रणं यदा भवति तत्र एवम् अक्षराणाम् अधस्तात् उपरिष्टाद् वा कापि रेखा न भवति उदात्तः इति ओके उदात्त तत्र न भवति अक्षराणां किं भवति एवं भवति पश्यतु यदा यदा तत्र पश्यतु एतदपि कुत्रचित् एतत् पुस्तकं कर्णाटकस्य अस्ति कर्णाटकतः मुद्रितमस्ति तेन कुत्रचित् तादृशी ईषत् परिवर्तनमपि कदाचित् दृश्यते पश्यतु उदात्तः अक्षराणाम् अधस्ताद् उपरिष्टाद् वा कापि रेखा न भवति उदात्तानां तदनन्तरं पुनः यदा आयु पश्यतु अनुदात्तः इत्यस्य कथं भवति अक्षराणाम् अधस्ताद् एषा रेखा भवति अक्षराणाम् अधः एवं रेखा भवति एतादृशी रेखा भवति तर्हि तेन वयम् अस्माभिः ज्ञातव्यम् अनुदात्तः इति अवगन्तव्यम् तत्र पश्यतु एवमस्ति स्वरितः इति अक्षराणाम् उपरिष्टाद् एषा रेखा भवति इति अस्ति तर्हि एवं पश्यति एतादृशरूपाणि दृश्यन्ते तत्र एतादृशं मुद्रितं भवति इति परन्तु अहं न पश्यामि तत्र कुत्रचित् उदात्तस्य उपरि एवमपि दृश्यते कुत्रचित् सम्प्रदायः तथापि दृश्यते कुत्रचित् अर्थात् उदात्तस्य उपरि भवति स्वरितस्य किमपि न भवति स्वरितं प्लेन् भवति तथापि दृश्यते कुत्रचित् अस्तु नाम परन्तु इदानीम् अग्रे गच्छामः वयं स्पष्टप्रतिपत्तये यदा ऋगेषा प्रदर्श्यते इति उक्तम् यदा एक ऋग्वेदमन्त्रः अत्र ऋक् दृश्यते तत्र एतदस्ति अग्निमीले पुरोहितं यज्ञस्य देवमृत्युजम् इति तत्र दत्तमस्ति वयम् एतत् पश्यामः तर्हि तत्र कथमस्ति मी इति अस्ति मी इति तत्र ईकारः स्वरितः दृश्यते अनन्तरं पुनः कः वर्णः दर्शितः अस्ति तत्र यदा अ इति अ इत्यस्य उपरि किमपि नास्ति अ इत्यस्य उपरि किमपि नास्ति चेत् सः वर्णः कीदृशः भवति उदात्तः भवति ग्नि इत्यस्य उपरि अपि किमपि नास्ति ग्नि इत्यस्य उपरि अपि किमपि नास्ति तर्हि सः वर्णः अपि किं भवति उदात्तः इदानीं भवन्तः वदन्तु अग्रे पुनः तृतीयवर्णः मी इति अस्ति मी इति स्वरितः रैट् तदनन्तरं ले उदात्तः आम् पू उदात्तः रो उदात्तः हि स्वरितः तम् उदात्तः य अनुदात्तः उदात्तः स्वरितः दे अनुदात्तः व उदात्तः मृ उदात्तः त्वी उदात्तः ज स्वरितः उदात्तः जम् स्वरितः पश्यतु केवलम् एक परिचयाय केवलं कारणं अस्माभिः ज्ञातव्यम् उदात्त अनुदात्त स्वरित इति तत्र त्रिधा भेदः अस्ति इति केवलं ज्ञानाय कुत्रचित् मुद्रणेषु एवं दृश्यते तर्हि एतद् अस्माभिः अवगन्तव्यं पाणिनेः सूत्रेषु कुत्रचित् स्वरविधायकसूत्राणि भवन्ति न भवन्ति इति न तत् सर्वं वैदिकप्रक्रिया इति वैदिकस्वरप्रक्रिया इति कश्चन भिन्नः भागः तद् सामान्यविवरणेषु न अन्तर्भवति परन्तु कुत्रचित् सूत्रेषु यदा नियमेषु दृश्यते उदात्तः भवति अत्र अनुदात्तः भवति अत्र स्वरितः भवति इत्युक्ते अस्माभिः ज्ञातव्यम् एवमेवं भवति यदा सन्धिकार्याणि कुर्मः तत्रापि कुत्रचित् स्वरनियमाः भवन्ति परन्तु वयं तु उच्चारणे तत् कर्तुं तावदधिकं वयं कर्तुं न शक्नुमः एनिवे अग्रे गच्छामः वयं तर्हि महोदय एकः प्रश्नः ला कः अक्षरः अत्र ला अग्निमीले अत्र ल इति कश्चन वर्णः अस्ति वेदे प्रयुज्यते सत्यं तस्य उच्चारणं तदपि एकैकप्रदेशे एकैकप्रकारेण उच्चारणं कुर्वन्ति
वस्तुतः मम तु वेदाभ्यासः नास्ति, तेन कारणेन अहम् एतस्मिन् विषये तावद् मम यावत् ज्ञानमस्ति तावद् उक्तवान्। अनन्तरं ये वेदं जानन्ति ते एव तत्र उत्तरयितुं शक्नुवन्ति। मम वैदिकसंस्कृतस्य अभ्यासः मम अत्यल्पः, अहं तस्मिन् विषये प्रमाणं न। द्वितीयः विषयः स्वराणाम् अन्तर्भेदविषये। 22 स्वराणाम् एकैकोऽपि, तर्हि पुनः आहत्य वयं दृष्टवन्तः 22 स्वराः। 22 स्वरेषु पुनः तेषाम् उदात्त अनुदात्त स्वरितश्चेति तत्र पुनः त्रिविधः भवति इति तत्र उक्तं। तर्हि एवं च सर्वे स्वराः उदात्ताः अनुदात्ताः स्वरिताश्च इति त्रिविधाः भवन्ति इति तस्य फलितः अर्थः। एते त्रिविधाः अपि प्रत्येकं पुनः अनुनासिकाः अननुनासिकाश्च द्विविधाः एतदपि अस्ति। अनुनासिकवर्णाः अपि भवन्ति, एतेषां भेदः अननुनासिकः भवति, अर्थात् नासिकया सह उच्चार्यमाणः वर्णः अनुनासिकः, तत्र साक्षात् उच्चार्यमाणः वर्णः अननुनासिकः इति, न अनुनासिकः अननुनासिकः इति तत्र। तदर्थं यदा एक चन्द्रस्य कला इव तत्र एकं दृश्यते उपरि, तद् भवन्तः जानन्ति। एवं च ह्रस्वः षोढा, ह्रस्वः इदानीं कियत् भवति, तर्हि ह्रस्वः 6 प्रकारकः भवति। किमर्थं? तत्र ह्रस्व उदात्त अनुनासिकः, ह्रस्व उदात्त अननुनासिकः इति द्विधा। पुनः तत्र एवं दीर्घ उदात्त अनुनासिकः, दीर्घ उदात्त अननुनासिकः, एवमेव गच्छति। तदा एक टेबल् मध्ये दर्शयामि तत्र अग्रे, एतत् पश्यतु। तत्र अनन्तरम् अन्तिमं पश्यामि अहं कथं भेदाः भवति इति। वयम् एक कोष्टके वयं पश्यामः। इदानीम् अनुनासिकाः इति वदन्ति। तत्र एवमस्ति, मुखसहित नासिकया उच्चार्यमाणः वर्णः अनुनासिकः इति अस्ति नियमः। मुखसहित नासिकया उच्चार्यमाणवर्णाः अनुनासिकाः। तदर्थं पाणिनेः सूत्रमस्ति 118 इति, अष्टाध्यायी क्रमे 118 मुखनासिकावचनो अनुनासिकः इति सूत्रमस्ति। मुखनासिकावचनो अनुनासिकः इति सूत्रम्। अर्थात् किमस्ति तस्य आशयः? मुख सहित नासिकया, अर्थात् द्वयमपि इति भवति, इति उक्तम्। इति उक्तं चेत् मुखमपि भवति, तत्र नासिकायाः अपि भवति। केचन जनाः सर्वेषां केचन भवन्तः जानन्ति, केचन सर्वदा अनुनासिकेनैव उच्चारणं कुर्वन्ति। यदा अस्माकं पीनसः भवति तर्हि सर्वदा अनुनासिकं भवति। तर्हि एवम् एतत् केषाञ्चन उच्चारणे भवति। परन्तु अनुनासिकानां लक्षणं नाम मुखसहित नासिकया उच्चार्यमाणाः वर्णाः अनुनासिकाः इति तस्य लक्षणम्। एवं लिखन्ति, यदा तत्र पश्यतु, इति पठन्ति। यदा तत्र पाणिनीयशिक्षायाम् अनुनासिकवर्णानाम् उच्चारणं कथं करणीयमित्यत्र तत्र वदति पाणिनीयशिक्षायां, यथा सौराष्ट्रिको नारी तक्र इत्यभिधीयते इति। सौराष्ट्रिको नारी इति सौराष्ट्रप्रदेशः, गुर्जरप्रदेशः, तत्र पार्श्वे यदा महिलाः तक्रविक्रयणार्थं गच्छन्ति, तक्रविक्रयणार्थं घटे तक्रं स्थापयित्वा तक्रा इति उच्चार्यते, तक्रा इति उच्चार्यते। तर्हि तक्रशब्दस्य अन्तिम तत्र तेषाम् अनुनासिक उच्चारणं भवति, तक्रा इति वदति, तक्रा इति वदति। तर्हि तत्र पाणिनीयशिक्षायाम् एवं वदति, यथा सौराष्ट्रिको नारी तक्र इत्यभिधीयते इति। सौराष्ट्रिका नारी यदा नितल् भगिनी कदाचित् अधिकं वक्तुं शक्नुवन्ति, तर्हि एवमस्ति। तर्हि तक्र इत्यभिधीयते इति तत्र यदा जनाः यदा मार्गे गच्छन्ति स्म, तत्र एकं ज्ञातव्यमस्ति। तर्हि पुरातनकाले तक्रविक्रयणं कर्तुं याः महिलाः बहिर्गच्छन्ति ताः अपि संस्कृतेनैव कथयन्ति स्म इति तस्य अपरः आशयः अपि अस्ति। अर्थात् संस्कृतं तत्र भाषितभाषा आसीत् वा न वा इति विषये
सन्देहलेशोऽपि न, सन्देहलेशोऽपि न। तत्र जनाः वदन्ति एषा भाषा तथा नास्ति, तथा किमपि नास्ति। अस्तु नाम व्यञ्जनेषु व्यञ्जनेषु तत्र एवं भवति। एते पञ्चव्यञ्जनानि नित्यम् अनुनासिकाः। तत्र वस्तुतः अत्रापि कश्चन मुद्रणदोषः अस्ति। तत्र तत्र एवमस्ति, एतत् ट नास्ति वस्तुतः, एतद् ङ अस्ति। तत्र कः वर्णः भवति? एकनिमेषः। एषः वर्णः, एषः वर्णः अस्ति। तत्र एषः वर्णः अस्ति। ङ ञ न न म एते वर्गपञ्चमाः, वर्गपञ्चमाः इति। यदा व्यञ्जनेषु वर्गपञ्चमाः अपि अनुनासिकस्वराः, अनुनासिकवर्णाः भवन्ति। इत्येतानि पञ्चव्यञ्जनानि नित्यम् अनुनासिकाः। य ल व एतानि त्रीणि व्यञ्जनानि, एते अपि अनुनासिकसंज्ञाः भवन्ति। एतस्यापि अनुनासिकप्रयोगः अस्ति। तत्र पुनः तत्र भेदः अस्ति। कः इत्युक्ते, यदा एवम् इदानीम् अनुनासिकाः अपि सन्ति, अनन्तरम् अननुनासिकान्यपि सन्ति। अत्र य ल व इति त्रयाणां कथं भवति? तत्र अनुनासिकप्रयोगः अपि अस्ति तेषाम्, अनन्तरम् अननुनासिकप्रयोगः अपि तेषां वर्णानां भवन्ति इति तत्र विशेषः। तदनन्तरं पुनः इदानीं वयम् एतस्य अननुनासिकाः इति, नासिकां विना कण्ठादिना उच्चार्यमाणाः वर्णाः अननुनासिकाः। तत्र नासिकायाः साहाय्यं तत्र न भवति। तत्र नासिकां विना कण्ठादीनाम् उच्चार्यमाणाः वर्णाः अननुनासिकाः। तत्र यथा आ इ उ इत्यादि वर्णाः सामान्य प्लेन् यदुच्चार्यते सामान्यरूपेण ते एतादृशाः भवन्ति। तत्र एषः एतस्य सङ्ग्रहः। अर्थात् अहं यदा उक्तवान् आ इ उ ऋ इत्येते पञ्चैव ह्रस्वस्वराः। ए ऐ ओ औ इत्येते नित्यं दीर्घाः एव, कदापि ह्रस्वाः न। परन्तु अहं बुद्ध्या तत्र संस्कृते इति उक्तमस्ति। भवान् किमर्थं संस्कृते इति वदति इति प्रश्नः कदाचित् स्यात्। परन्तु कासुचित् भाषासु एकारस्य एतेषां वर्णानां ह्रस्वः अपि अस्ति। यदा उदाहरणं, मम मातृभाषा मलयाळभाषा अस्ति, मम मातृभाषा मलयाळमस्ति। तर्हि मलयाळभाषायाम् एकारः ह्रस्वः अपि अस्ति, ओकारः ह्रस्वः अस्ति, औकारः एकारः अनन्तरम् ओकारः ऐ औ तथा नास्ति, एकारः ओकारः एतयोः द्वयोः अपि तत्र ह्रस्वप्रयोगः अपि अस्ति। तर्हि एवम् अन्य कदाचित् तमिळ् भाषायामपि अस्ति। तमिळ्भाषायामपि अस्ति। श्रीराम भवान् आगतवान् वा? अस्तु, तर्हि मम लाभाय अभूत्। तमिळ् भाषायामपि अस्ति खलु, तत्र एण्डे निण्डे इत्यादि प्रयोगाः यदा भवन्ति। मलयाळभाषायामपि मम इत्यार्थे तेलुगु वस्तु इदानीं इत्युक्ते तर्हि कन्नडभाषायामपि स्यात्। तर्हि तत्र एवमस्ति। तत्र सर्वत्र तेन कारणेन अत्र संस्कृते इति तत्र उक्तं। संस्कृते ए ऐ ओ औ इत्येते नित्यं दीर्घाः। अन्यासु सौत् इण्डियन् दक्षिणभारतीयभाषासु तथा नास्ति। तत्र कदापि ह्रस्वाः न भवन्ति। अस्तु नाम आ इ उ ऋ ए ऐ औ औ इत्यादि अष्टावेव दीर्घस्वराः। एते दीर्घस्वराः भवन्ति। पुनरपि अहं वदामि, ऋकारस्य मुद्रणदोषः अस्ति। तत्र ऋकारविषये मुद्रणदोषः अस्ति। यदा फोण्ट् समस्या अस्ति तत्र, तेन कारणेन तत्र कश्चन अपरः वर्णः भवति खलु। तत्र अहम् एकनिमेषं पश्यामि, अत्र अस्ति वा इति एकवारं पश्यामि। एकनिमेषः। न, एषा एका समस्या तु अस्ति एव। अत्र यत्किमपि फोण्ट् दृश्यते तत्र कुत्रापि तत्र दीर्घः न दृश्यते, तत्र ह्रस्वः एव मुद्रितः दृश्यते। एनिवे अग्रे गच्छामः। तर्हि वयं पश्यामः, दीर्घऋकारः नास्ति। तर्हि आ इ उ ऋ ए ऐ ओ औ इत्येते नवैव प्लुतस्वराः। इत्थम् आहत्य 22 स्वराः भवन्ति इति उक्तम्।
पश्यतु एतदेव अहम् उक्तवान् अहम् तत्र एक चार्ट् अस्ति तदाधारेण एवम् एतस्य एवं वयं विभक्तुं शक्नुमः विभज्य वयं द्रष्टुं शक्नुमः ह्रस्वभेदाः क्षम्यताम् एकः प्रश्नः पूर्वस्मिन् पुटे दोषः कस्मिन् अक्षरे इति न अवगतम् ऋवर्णे ऋकारः ऋकारस्य दीर्घ उच्चारण संदर्भे अत्र इतोपि अधः एक मार्किंग आवश्यकमस्ति ऋ इति एक मात्रा दर्शनं करणीयं तर्हि मम हस्ते विद्यमान फॉन्ट मध्ये तथा न भवति तत् इति कृत्वा तत्र सः स्थायी दोषः जातः तत्र समस्या अस्ति अस्तु नाम उदात्तादीनां स्पष्टप्रतिपत्ति इति एक टेबल एतेन वयं सामान्येन ह्रस्व दीर्घ प्लुत स्वराणां वस्तुतः कति भेदाः सन्ति इति आहत्य 18 भेदाः भवन्ति यस्य वर्णस्य ह्रस्वः दीर्घः अनन्तरं प्लुतः इति भवति तेषां वर्णानाम् आहत्य 18 भेदाः भवन्ति 18 भेदाः भवन्ति यदि कस्यचित् वर्णस्य दीर्घः नास्ति तर्हि 6 न्यूनं भवति कस्यचित् वर्णस्य ह्रस्वः नास्ति तर्हि 6 न्यूनं भवति यदा उदाहरणम् एकारः एकारस्य ह्रस्वः नास्ति एकारस्य ह्रस्वः नास्ति चेत् दीर्घः भवति प्लुतः भवति तर्हि 12 भेदः भवति यस्य वर्णस्य यदा यदा दीर्घः नास्ति तर्हि तत्र किं भवति ऋकारविषये वयम् उक्तवन्तः ऋकारविषये तत्र दीर्घः नास्ति तर्हि तत्र किं भवति तत्र 12 भेदाः भवन्ति 12 भेदाः भवन्ति तर्हि एकैकं पश्यतु उदात्त अनुनासिकः उदात्त अननुनासिकः अनुदात्त अनुनासिकः अनुदात्त अनुनासिकः स्वरित अनुनासिकः स्वरित अनुनासिकः इति ह्रस्व इति योजनीयं ह्रस्व उदात्त अनुनासिकः भवन्तः एकवारं वदन्ति वा ह्रस्व उच्चारणं कुर्मः वयम् एकवारं ह्रस्व इति योजनीयं प्रथमे ह्रस्व उदात्त अनुनासिकः ह्रस्व अनुदात्तानुनासिकः स्वरितानुनासिकः कथं वक्तव्यं ह्रस्व स्वरित अनुनासिकः एवं करोतु तर्हि सरलं भवन्तः सन्धिं किञ्चित् विच्छिद्य वक्तुं शक्यते ह्रस्व स्वरित अनुनासिकः ह्रस्व स्वरित अननुनासिकः इदानीं दीर्घविषये वदामः दीर्घ वयं मिलित्वा वदामः दीर्घ उदात्त अनुनासिकः दीर्घ उदात्त अनुनासिकः दीर्घ अनुदात्त अनुनासिकः दीर्घ स्वरित अनुनासिकः दीर्घ स्वरित अनुनासिकः राइट अग्रे प्लुत उदात्त अनुनासिकः प्लुत अनुनासिकः प्लुत उदात्त अनुनासिकः अनुदात्त अनुनासिकः प्लुत स्वरित अनुनासिकः प्लुत स्वरित अनुनासिकः तर्हि अ इ उ इत्येतेषां प्रत्येकम् 18 भेदाः किमर्थम् एतेषां 3 प्रकारेषु उच्चारणम् अस्ति यदा अ इ उ ऋ एतेषां 4 वर्णानां ह्रस्वः अपि अस्ति दीर्घः अपि अस्ति प्लुतः अपि अस्ति तेन कारणेन 18 भेदाः ऋकारस्य 12 किमर्थं तस्य दीर्घः नास्ति ऋवर्णस्य दीर्घः नास्ति ऋवर्णस्य दीर्घः नास्ति इति कृत्वा 12 भेदाः 6 यदा यदा ह्रस्वः अपि भवति प्लुतभेदः अपि भवति तदनन्तरम् एचामपि 12 एच् इत्युक्ते एकम् ए ओ ऐ औ
एतेषामपि किमर्थं भवति 12 द्वादश तेषां ह्रस्वाभावात् तेषां ह्रस्ववर्णः नास्ति तेन कारणेन 12 भेदः इति सामान्यतः एतस्य स्वरूपं। तर्हि इदानीं स्वराणां कति भेदाः सन्ति इति इदानीं वयम् अत्र अवगतवन्तः। तत्र एते वस्तुतः स्वरभेदाः। कारण सन्धिकार्यार्थं यदा वयं गच्छामः स्वरसन्धिनिमित्तम् एतेषाम् अवगमनम् अत्यन्तं महत्त्वपूर्णम् अस्ति। एतद् विना वयं सन्धिविषयं पठितुं न शक्नुमः। तर्हि वयम् अग्रे गच्छामः। इदानीं भवन्तः चिन्तां मा कुर्वन्तु, समाप्तं नास्ति वर्गः। एतद् वस्तुतः अहं गतसप्ताहस्य कृते मया कृता सिद्धता अस्ति, परन्तु गतसप्ताहे अस्माकं किञ्चित् विलम्बेन गतमिति कृत्वा तन्न जातं। तर्हि इदानीं वयम् एवं कुर्मः। एकनिमेषः, एकनिमेषः। भवन्तः मम स्क्रीन् द्रष्टुं शक्नुवन्ति? रैट्, ओके, अस्तु। इदानीम् अस्माकम् अग्रिम यदा स्वरविषयकम् उक्तम् इदानीं तत्र अपरः कश्चन विषयः आरभते। तत्र एवमस्ति, इदानीं पश्यतु, तत्र अयोगवाहाः इति केचन वर्णाः। अयोगवाहाः तद् वयं गतसप्ताहे अहम् ईषन्मात्रेण अयोगवाहानां विषये उक्तवान्। न विद्यते योगः, न विद्यते योगः इति अयोगः। अयोगः, योगः नाम सम्बन्धः, योगः नाम सम्बन्धः। तथा यदा अत्र आगमनात् पूर्वम् अहम् एकं किञ्चित् वक्तुम् इच्छामि। एकनिमेषः। गतसप्ताहे वर्गे कश्चन मां पृष्टवान्, यदा माहेश्वरसूत्रेषु यदा अकार इकार उकारादिकं भवति खलु, तर्हि तत्र तु दीर्घः प्लुतः इत्यादिकं न दृश्यते खलु इति कश्चन मां पृष्टवान् अथवा पृष्टवती, अहं न स्मरामि। प्रश्नः आगतः आसीत्। माहेश्वरसूत्रे यः अकारः भवति तद् रेप्रेसेंट करोति 18 भेदानामपि रेप्रेसेंटेशन अस्ति तत्र। अर्थात् अ इ उ इत्यत्र अन्तर्भूतमस्ति। अर्थात् अ इति वर्णः सर्वेषामपि अकाराणाम् अन्तर्भावः तत्र अस्ति। तेन पाणिनेः माहेश्वरसूत्राणि जातिवाचकानि इति उच्यन्ते। तद् व्यक्तिशः न, व्यक्तिवाचकानि न। अर्थात् ह्रस्व दीर्घ प्लुत इति व्यक्तिशः तत्र नास्ति। अ इति सर्वम् अकार गोत्रं गृह्णाति, अकारस्य पूर्णं कुलं गृह्णाति तत्र। अर्थात् सर्व 18 भेदानामपि अन्तर्भावः अवर्णे अस्ति। तेन कारणेन ते सर्वे जात्यर्थे इति उच्यन्ते। जात्यर्थकाः, जात्यर्थः तत्र पूर्ण यदा तत्र सिंगुलर् एक व्यक्तिविशेषः नास्ति, केवलः ह्रस्वाकारः दीर्घ इति तत् नास्ति। तदेव एते तद् गतसप्ताहे अहम् उक्तवान्, यदा पुनः अग्रे अहं वदामि इति। अस्तु। यदा न योगं वहति इति अयोगवाहाः अन्वर्थसंज्ञा अस्ति। कुत्र योगं न वहति, कुत्र सम्बन्धः नास्ति? एतेषां वर्णानां माहेश्वरसूत्रेषु सम्बन्धः नास्ति। माहेश्वरसूत्राणि 14 सूत्राणि अ इ उन् तदग्रे अहं दर्शयामि। रोल् ऋक् ए ओम् इति तदपि अस्माभिः ज्ञातव्यमस्ति। तदा एव सन्धिकार्यं वयं कर्तुं शक्नुमः। माहेश्वरसूत्राणामपि किञ्चित् परिचयः अस्माकम् आवश्यकः। तर्हि माहेश्वरसूत्रेषु अनिच्चारिताः अपि प्रयोगं ये निर्वाहयन्ति ते अयोगवाहाः इति उच्यन्ते। अर्थात् माहेश्वरसूत्रे डायरेक्ट् एतेषाम् उल्लेखः न, परन्तु अ इ उन् इत्यादि 14 सूत्राणि महेश्वरेण पठितानि। तत्र कथा अस्ति एवं, शिवः पाणिनेः पुरतः आगत्य तत्र एक ढक्का इति तस्य उपकरणं तस्य वादनं कृतवान् इति 9-5 इत्युक्ते 14 वारं तत्र ढक्का नादं कृतवन्तः। ततः ये ध्वनयः आगताः ते माहेश्वरसूत्राणि, तानि माहेश्वरसूत्राणि इति काचित् कथा अस्ति। परन्तु कथा पार्श्वे तिष्ठतु, एतत्तु पूर्णव्याकरणशास्त्रस्य निबन्धनाय स्वराणां व्यञ्जनानां च एक विशिष्टप्रकारेण तत्र क्रमीकरणमस्ति वस्तुतः माहेश्वरसूत्राणि। तद् किमर्थम् इत्युक्ते अग्रे शास्त्रविवरणाय शास्त्रप्रतिपादनाय तत्र कश्चन उपायः सः।
कश्चन उपायः सः अर्थात् किञ्चित् रीअरेञ्ज्मेण्ट् आफ् वोवल्स् एण्ड् कन्सोनेन्ट्स् इति तद् किञ्चित् तद् एकविशिष्टप्रकारेण आचार्यः कैटेगराइज करोति तेन किं भवति अग्रे शास्त्रविवरणाय सरलता भवति इति आशयेन तद् शिवः आगतवान् वा महेश्वरः आगतवान् वा सः नृत्यं कृतवान् वा ततः ढक्कानादम् आगतं वा इति सर्वं तद्भिन्नः विषयः परन्तु वैज्ञानिकदृष्ट्या किञ्चित् शास्त्रदृष्ट्या आचार्यः एकवर्णानां किञ्चित् शास्त्रविवरणार्थं तत्र प्रतिपादनम् अथवा विन्यासः इति तस्य आशयः अस्तु नाम माहेश्वरसूत्रेषु केचन वर्णाः न दृश्यन्ते परन्तु प्रयोगे दृश्यन्ते परन्तु माहेश्वरसूत्रेषु न सन्ति ते अयोगवाहाः इत्युच्यन्ते तत्र पश्यतु वक्ष्यमाणाः अग्रे वदन्ति अनुस्वारादयः तत्र न उक्ताः किन्तु ते प्रयोगे श्रूयन्ते अतः माहेश्वरसूत्रेषु अयुक्ताः सन्तः इत्युक्ते कः अर्थः सम्बन्धम् अप्राप्ताः अर्थात् तत्र सम्बन्धः न भवति प्रयोगं निर्वाहयन्ति इति अयोगवाहाः इत्युच्यन्ते अन्वर्थं नाम तन्नाम अन्वर्थमस्ति न योगं वहति इति अयोगवाहाः कुत्र सम्बन्धं न वहति माहेश्वरसूत्रेषु सम्बन्धं न वहति इति अयोगवाहाः पश्यामः एते चत्वारः अयोगवाहाः के भवन्ति भवन्तः एकवारं पठन्तु अनुस्वारः विसर्गः मूल्यः उपध्मानीयः इति चत्वारः अयोगवाहाः अनुस्वारः विसर्गः जिह्वामूलीयः उपध्मानीयः इति चत्वारः एते माहेश्वरसूत्रेषु न सन्ति परन्तु उच्चारणे सन्ति प्रयोगे सन्ति अनुस्वारः तु अस्ति एव विसर्गः तु अस्ति एव जिह्वामूलीयानामपि प्रयोगः भवति वयं कुर्मः वा न वा इति भिन्नः विषयः परन्तु अस्ति उपध्मानीयः अपि अस्ति परन्तु एते माहेश्वरसूत्रेषु न सन्ति पश्यतु अनुस्वारः इति अनुस्वारस्य विषये किञ्चित् स्वरेभ्यः परः एव नासिकया अनुस्वारः उच्चार्यते यदा वयम् इति वदामः कम् इति स्वरात् परं भवति तत्र पश्यतु अनुस्वारस्य चिह्नं स्वरस्य उपरि बिन्दुरूपेण लिख्यते भवन्तः जानन्ति इति कृत्वा अहं शीघ्रम् अग्रे गच्छामि विसर्गः भवन्तः जानन्ति स्वरेभ्यः पर एव तत्तस्वरस्थानेन जनाः हा हा इत्यादिकम् एतस्य उच्चारणं कुर्वन्ति वस्तुतः विसर्गः हकारः नास्ति एतयोर्मध्ये महान् भेदः अस्ति परन्तु वयम् अवगमनाय तत्र किं वदामः एवमेव यदा इदानीम् अत्र यः वर्णः एतस्य कथं भवन्तः उच्चारणं कुर्वन्ति तर्हि आ अनन्तरं हा लिखति अनन्तरं हा लिखति तर्हि तस्य कथम् उच्चारणं करोति कथम् उच्चारणं कुर्वन्ति एषः एकः विषयः महत्त्वपूर्णः अस्ति तत्र उच्चारणे एषः एकः महत्त्वपूर्णविषयः अस्ति तत्र किमस्ति इति उभयोरपि उच्चारणं तु तथैव वयम् उच्चारणं कुर्मः तत्र यदा दृष्टवान् यदा पाठनकालेपि आदितः एव यदा पाठनकाले एवमेव पाठयन्ति कथं यदा इदानीम् अहं लिखामि अत्र तत्र अहं लिखामि यदा पठन्तु भवन्तः उच्चारणं कुर्वन्तु इदानीम् एतस्यापि उच्चारणं कः भेदः कुत्र विसर्गः यदा पश्यतु रामः तर्हि रामः इति वयं वदामः एवमपि समानमेव अस्ति खलु वस्तुतः एवमस्ति एतस्य कथम् अस्ति इत्युक्ते एतस्य उच्चारणे तद् वस्तुतः एवं
राम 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 तत्र केवलं तावदेव राम। हकारः वस्तुतः न राम स क एतावत् पर्याप्तं परन्तु वयं तद् किं कुर्मः उक्त्वा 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 कालेन कालेन एवं क क इति वक्तव्यं क न कः कः इति पाठयति कः कः इति पाठयित्वा किं जातम् इदानीं विसर्गस्य उच्चारणं हकार इव जातं वस्तुतः तर्हि हकार विसर्गयोः उच्चारणे भेदं वयम् अवगन्तुं न शक्नुमः यश ककार हकारः वा विसर्गः वा इति प्रयोगेन वयं कुर्मः अस्तु नाम जिह्वामूलीयः जिह्वायाः लारिंग्स् इति भवति जिह्वायाः मूले यस्य उच्चारणं भवति ते वर्णाः जिह्वामूलीयाः यदा यदा बालः करोति इति अस्ति बालः करोति तत्र जिह्वामूलीयस्य चिह्नम् अस्ति तत् अर्धविसर्गसदृशः इति उच्यते अर्धविसर्गः यदा विसर्गः इति शून्याकारः तदेव क्रॉस करोति तर्हि तस्य अर्धभागः तदा कर्तनं करोति एक शून्यं तत् कर्तनं करोति चेत् एकः भागः एवम् अर्धचन्द्राकृति भवति तर्हि एक अर्धचन्द्राकृति उपरि अनन्तरम् एकम् अधः उल्टा तर्हि तद् वस्तुतः किं भवति तत्र जिह्वामूलीयस्य चिह्नं भवति तर्हि कथं भवति बालः करोति इति अस्ति तर्हि यदा तत्र विसर्गस्य स्थाने तत्र जिह्वामूल्यं भवति चेत् उच्चारणं कथं भवति बालः करोति बालः करोति बालः करोति तर्हि बालः तत् जिह्वामूल्यं तत् कुतः भवति जिह्वायाः इतः आगच्छति जिह्वामूलीयवर्णः इति भवति यदा चैत्रः खनति तर्हि वयं तत् जिह्वामूलीय कुर्मः चेत् चैत्रः खनति तर्हि तस्य पूर्वं किञ्चित् यत् स्ट्रेस् भवति तद् वस्तुतः जिह्वामूलीयः तत्र चैत्रः खनति इति भवति तत्र जिह्वामूलीयः जिह्वायाः मूले भवति इति कृत्वा जिह्वामूलः जिह्वा इति तस्य मूलभागे यत्र जिह्वायाः उत्पत्तिस्थानं भवति मूलभागः ततः सः भवति इति कृत्वा तस्य नाम किं भवति जिह्वामूलीय इति उच्यते महोदय मम एकः प्रश्नः अस्ति कीबोर्ड मध्ये सिंबल अस्ति वा जिह्वामूलीयस्य सिंबल अस्ति वा द्रष्टव्यं भवति महोदय अहं न स्मरामि एतत् नास्ति इति मन्ये अहं न जानामि एतत् मम छात्रेण कृत्वा दत्त मम रहस्यम् उद्घाटयामि मम छात्रेण कृत्वा दत्त स्लाइड्स् सन्ति मम तु बहु कार्याणि भवन्ति अहं एतादृशं कृत्वा उपवेष्टुं मम बहु अहं न जानामि परन्तु अहं पृष्ट्वा कथयामि कदाचित् सः अत्र अस्ति वा इति न जानामि निरञ्जनः अत्र अस्ति वा न दृश्यते नास्ति महोदय बहु कष्टं भवति नास्ति इति मन्ये कथञ्चित् तत् कारयित्वा दत्तवान् अहं न जानामि सः किं टेक्निक् तत्र कृतवान् एतत् कर्तुम् इति अहं न जानामि कदाचित् किमिति थीसिस् मध्ये कृतवती बहु कष्टं जायते भवति आम् रैट् एतस्य नास्ति इति मन्ये अस्तु नाम अग्रे गच्छामः उपध्मानीयः इति उच्यते ध्मा इत्युक्ते टु ब्लो इत्यर्थे ध्मा इति धातु तर्हि उपध्मा यदा तत्रापि एवमस्ति बालः पिबति इति उच्चारणं भवति बालः पिबति तत्र किमस्ति इति श्रूयते तद् वस्तुतः उपध्मानीयः यदा पूर्णध्मा नास्ति पूर्णं यदा ध्माति इत्युक्ते किमस्ति ध्माति शङ्खं ध्माति टु ब्लो ध्माति इति वदति तर्हि तस्य अर्थं भवति उपध्मा पूर्णं न पूर्ण फू इति नास्ति इति अस्ति तर्हि कफ पठति यदा तत्र वृक्षः फलति बालः पिबति इति उच्यते तद् वस्तुतः उपध्मानीयः तस्य उच्चारणम् उपध्मानीयः लौकिकप्रयोगेषु वयं सामान्यतः एतेषाम् अयोगवाहानाम् एतेषां न प्रयोगः भवति अनुस्वारविसर्गः तु भवति परन्तु
जिह्वामूलीयस्य वा उपध्मानीयस्य वा तावान् प्रयोगः न तावत्पर्यन्तं महोदय प्रयोगवाहः। एकः प्रश्नः अस्ति उपध्मानीयः तत्र उच्चारणं फ एव भवति फ न भवति फ अपि न भवति एतावत् भवति बालः पठति बालः पठति बालः पठति तर्हि पकारस्य पूर्वं फ न एकया दृष्ट्या यदा ब्लो इति तावदेव अस्ति यथा मामकाः पाण्डवाश्चैव सत्यं यदा मामकाः पाण्डवाश्चैव सत्यं सत्यं तदेव तदेव धन्यवादः अस्तु तर्हि व्यञ्जनानां विषये अपि किञ्चित् वयमेवं कुर्मः वा इदानीम् अस्माकम् अहं पश्यामि इदानीं 7:29 अभवत् तर्हि वयम् अत्र तिष्ठामः व्यञ्जनानां विवरणेन सह अग्रिमसप्ताहे वयम् आरम्भं कुर्मः तत्र एकनिमेषः तत्र एवमस्ति यदा एतेषाम् एकनिमेषः एवम् एकवारम् अहं भवन्तं दर्शयामि एवम् एतदपि एकम् अस्ति तत्र एतादृशम् एक वर्णानां सन्धिविषये पठनाय एतादृशम् किं वदामः व्योमा तेषाम् एक किं वदामः तस्य नाम सीडी इति वदति खलु ऐप् अस्ति तादृशम् एकं प्राप्नोति भवन्तः तदपि एकवारं यदि प्राप्तुं शक्नुवन्ति तत्र एतादृश सर्वविवरणानि भवन्ति तत्र उच्चारणमपि भवति तत्र एतेषां सर्वेषां Sandhi is one of the basic operations of Sanskrit grammar. This CD will help you learn various sandhis of Sanskrit in a step-by-step manner with examples and animations. But before learning sandhis, there are a few basic things that a student needs to know. This section covers those prerequisites. एतादृशं तत्र स्वयं पाठयन्ति किञ्चित् कौतुकाय तत्र एवं स्वराणां विवरणं कुर्वन्ति तदनन्तरम् एतद् वर्णविभागः इदानीं मया प्रतिपादिताः सर्वे विषयाः अत्र सन्ति स्वयं राजन्ते इति स्वराः एते स्वराः स्वराणां भेदः अनन्तरम् एतत् सर्वं ते उच्चारणमपि कृत्वा यदा उच्चारणं राजन्ते इति स्वराः. A swara is a letter which can be pronounced independently without the help of any other letter. Swaras or vowels are 22 in number. They are of three kinds. एवमेवं तद् किञ्चित् विनोदाय एतद् पठितुम् आनन्दः भवति एतत् श्रुत्वा अपि पठितुं शक्नुवन्ति मम कर्कशध्वनि अपेक्षया अत्र मधुरस्वरेण प्रतिपादयन्ति इति भेदः यदा अत्रत्य स्वरः मधुरः स्वरः इति भेदः अस्ति एवं सर्वं तत्र अस्ति तदनुनासिक अनुनासिक इति विषयः दृश्यते तदनन्तरं पुनः एवं वयम् एतदपि अहं मध्ये वर्गे अहम् एतस्य उपयोगं करोमि यदा सन्धिं वयं रियल् सन्धि विषयं यदा वयम् आरम्भं कुर्मः तर्हि एतस्य सीडी वयम् उपयोगं कुर्मः अत्र बहवः अभ्यासाः सन्ति तद् वयं तस्मिन् काले यदा वयं पश्यामः पश्यतु एतस्य उच्चारणं वयम् एकवारं अयोगवाहाः. There are 4 ayogavahas. They are called Anuswara, Visarga, Jihvamoliya and Upadhmaniya. Anuswara is indicated by a dot above the swara. It can follow any swara such as im, etc. Visarga is indicated by 2 dots next to the swara. It can also follow any swara like aha, ihi, uhu, etc. Jihvamuliya पश्यतु एतेपि अह इहि उहु इत्येव उच्यन्ते पश्यतु अत्रापि एव सर्वत्र एवमेवं प्रचारः एतस्य half visarga and is used optionally in the place of visarga when visarga is followed by the letters ka or kha. For example, in the words Ramah karoti and Ramah khanati, the letter before k or k is the Jihvamuliya.
Upadhmaniya is similar to Jihvamuliya. It occurs when Visarga is followed by the letters P or K, as in Ramah Pathati and Taruh Phalati. You will learn more about Jihvamuliya and Upadhmaniya in the section on Visarga Sandhis. Syllables half Visarga, syllables half Visarga. अस्तु एतदस्ति वस्तुतः एक विषयः तर्हि इदानीं वयम् अद्य इतोपि विलम्बः जातः एतद् वस्तुतः भवन्तः अपि द्रष्टुं शक्नुवन्ति कश्चन विनोदाय अनन्तरम् एतद् वस्तुतः व्योमा इति तेषां प्रोडक्ट् अस्ति एतत् भवन्तः आन्लैन् एतत् स्वीकर्तुं शक्नुवन्ति तत् प्राप्नुवन्ति एतत् साफ्ट्वेर् इति मल्टीमीडिया CD अस्ति एतत् मल्टीमीडिया CD अस्ति अहं तत् अत्र मम कम्प्यूटर् मध्ये तत् प्ले कृतवान् तावदेव अस्तु इदानीं वयम् अत्र तिष्ठामः अग्रिमे शनिवासरे मम अग्रिमे शनिवासरे भवताम् अग्रिमे शुक्रवासरे रात्रौ वयं पुनः मिलामः श्रीराम अहम् एकनिमेषः भवान् एवं करोतु भवान् शान्तिमन्त्रं करोतु तदनन्तरं वयं वदामः वार्तां कुर्मः शान्तिमन्त्रं वदामि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः